सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरम् वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनम् वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् अथ शिवमहिम्नस्तोत्रम् पुष्पदन्त उवाच ्रह्मादीनामपि तदवसन्नास्त्वयि गिर अथा वाच्य ते त्वरव किं वापि सुरगुरोविस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन पुना भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन स्तु व्यस्तम् इसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिम् विदधत इहे ङ्काय स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वयि अनवसरदुस्थोहत धिय कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय नीशो मा भूर्यात् भुवनजननेक परिहरो यतो मन्दास्वां प्रत्यमरवर पतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदपथ्यमिति च रुचीनां वैचित्राजुकुटिलनापथजुषाम् ततो भक्तिश्रद्धा परगुरुगृणध्यां विशयत् स्वयं तस्तेभ्यां तव किमनुमृतिर्न भजति शास्यो यद्बाहो नभृतरणकण्डोपलवशान् श्रिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरः तिष्ठातै आसी ध्रुवमुपचितो यद्रिं सुत्राम्णो वरदपरमोच्चैरपि सति मघश्चक्रे वाण सितरि त्वचरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति पश्यन्निषत्पामितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि चायित्वं नटसि ननु शतलघुदेष्टिरसिते जगद्वीपाकारं जलधिवलयम् रणपाणिदक्षोऽस्तेतोऽयं त्रिपुरतृणमाडम्बरविधियैः क्रीडन्त्यो तिमसौ च द्रवपुषां त्रयाणां रक्षायै त्रिपुरहर क्रतुपतिरदेशस्तनुभृतां ऋषीणामाद्विज्यं शरणदशदस्यासुरगणम् दस क्रतुभेशस्त्व क्रतुफलविधानं व्यसनिनो ध्रुवं कर्तुश्रद्धा श्रद्धा विधुरमभिचार मपि सपत्राकृतममुन्तेद्यापि त्यजति न मृगौ व्याधरभसम् देहार्दघटना दवैति त्वामधामर thank <laughs> you thank Oh, भलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वौद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे शिवाय नमो पुषपरिणति चेतः क्लेशवश्यं क्व चेदम् तव शश्वद्रुद्धिः इति चकितममन्दीकृत्य मां वरदचरणयोस्ते वाक्यपुष्पोपहारम् तसितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानामीश असुरसुरमुनिन्द्रैरर्चितस्येन्दुमौलैर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहर हर्नवत्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्ना परो देवो महिम्नो नापरा स्तुतिः अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थम् ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशी कुसुमदशननामा सर्वगन्धर्वराज शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीत् दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः पुष्पदन्त श्री पुष्पदन्तप्रणीतम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवीश प्रीयतां मे सदाशिवः इति श्रीपुष्पदन्तविरचितं शिवमहिम्न सम्पूर्णम्